अवधातारम् अवानोचामणिष्यम् अवपश्चात्तात् अपरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वात्तात् साधरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्यं चिन्मयः तमानन्दमयस्तं ब्रह्ममयः तं सच्चिदानन्दाद्वितीयोऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगत्ततो जायते सर्वं जगतं तिष्ठति सर्वं जगति तं भूमिनापो नलो निलो नमः तं चत्वारिवाहात्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारे स्थितो नित्यं तं भविष्यत्त्रयात्मकः मां योगिनो ध्यायन्त नित्यं तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरों गणादीं पूर्वचार्यं गणादीं तरहं अनुस्वार परयः अतेन लुगं तारेण रत्नं एतत्तवनस्वरूपम् अकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्तरूपम् बिन्दुरुत्तररूपम् नागसन्धानं संहिता सन्धिः सैषा गणेशे विद्या जनक ऋषिः गायत्री छन्दः श्री महागणपतिर्देवता ओं गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं सुधारणं जगन्तं विप्राणं मोषध्वजं लम्बोदरं शूर्पकर्णकं रक्तवासनं रक्तगन्धानेक्ताङ्गं रक्तपुष्पैः सुभोजनं रक्तानकम्पिनं दैवं जगत्कारणमच्युतं नागिर्गोगन्तदोदये पुरुषासनम् एवं ध्यायते यो नित्यं स योगी योगिनां परः नमो भ्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते नमोदर एकदन्ताय विघ्नविनाशिने शिवसुराय श्रीवरदमूर्तये नमो नमः ओम सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाधिपदे स्वमां भवोत्तराय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलाय नमो बलप्रवदनाय नमः सर्वभूतगणाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तुभ्यः सत्पुरुषाय विष्णवे महादेवाय सर्वभूतानां ब्रह्मा शिवो मे सदा शिवोऽहम् यो वेदारोत्सर प्रोक्तो वेदाङ्गेद प्रेष्यः तस्य प्रकृतिलीनस्य परस्य महेश्वरः ईशानवे नमः शिवस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिजगन्धकाय त्रिकान्तिकाराय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः जय बोलो मोला शंकर भगवान की जय नमः पार्वती पतये हर हर महादेव शंभो शंकर ప్రతి అమావాస్యకు పౌర్ణమికి మన దేవాలయం చండీ హోమం అన్నప్రసాద వితరణ నవారణార్చనతోటి ప్రతి మనకు అమ్మవారికి నిత్యం మహిళా మండలతోటి ప్రతి లలిత శాస్త్ర పారాయణ ప్రతి శుక్రవారం ఆషాఢమాసం అంటే వారాహి నవరాత్రి ఉత్సవాలు అంటే గుడి కట్టి 3 సంవత్సరాలే ప్రతి నెలలో దిగ్విజయంగా కార్యక్రమాలు అంటే మా అధ్యక్షుల వాడతారు ధర్మ మా మహిళా మండలి కూడా ఈ కార్యక్రమాన్ని సపోర్ట్ చేస్తారు. సంకష్ట చవితి రోజు కూడా లక్ష్మీ గణపతి హోమం అభిషేకం మొన్న జరిగింది. ఇక్కడ సుబ్రహ్మణ్యేశ్వర सर्वमंगल मांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायणे नमोस्तुते हिरण्यवर्णां हरिणीं चमत्सदां चन्द्रान्निरन्मयी लक्ष्मीं जातवेदो ममामः कामभावः जातवेदो लक्ष्मीमुपगामिनीं यस्यां हिरण्यं लिङ्गेयं कामश्वं पुरुषानहम् अश्वपूर्वान्नदमध्यामसिनादप्रबोधिनीं
श्रियं देवीमुपस्महे श्रीर्मा देवीर्षदां कान्तोऽस्मितां हिरण्यप्राकाराम् आद्वानिलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपप्रये श्रियं चन्द्रां प्रभासां विजगादिदन्तीं प्रियं लोके देवस्तां धारां महकामपद्मीं शरणमहं प्रवर्तये लक्ष्मीं शतां ब्राह्मणे आदित्यवर्णे तपसो दिनाटोपनस्पतिस्तरुक्षोतबिल्वः तस्य फलानि तपसान्तरमायान्तरायाश्च बाह्यालक्ष्मीः उभयितमान्दे सपककीर्तनावसः भाषामलां ज्येष्ठामलक्ष्मीनाशाम्यहं गन्धद्वारान्तरादर्शामि च पुष्टाङ्गीशनीन्दः ईश्वरैकं सर्वभूतानां तामियोपप्रये श्रियं मनसत्कामाचोदन्वसीमहि पशूनां रूपमन्यः कद्यमे मया भूता मयि सन्नवकद्दम श्रियं भासे मे कुले मातरं पद्ममालिनीम् आपच्चुरन्तविघ्नानि निकवेवासमे गृह इददेवीं मातरं श्रियं भासे मे कुले आद्रां निष्करणीं पुष्टिं सुवर्णां हेममालिनीं पूजां हिरण्मयीं लक्ष्मीं जातवेदो ममानः आद्रां निष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममानः महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ओम एकदा ब्रह्मणो वरदे एकदैव यजमान आयुष्येयो ददाति सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते। जय बोलो विश्ववारिणी माता की जय। आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने आपदापहर्तारं दातारं सर्वसंपदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। बोलो वीर हनुमान की जय, स्वामी की जय। हनुमान श्रीकांताय कल्याण श्रीवेंकट निवासाय श्रीनिवासाय मंगलम मंगलम कौशलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मंगलम लक्ष्मी जनाक्षांत साक्षात्कृते श्रीमंगलाय सर्वेषां श्रीरंगेशाय मंगलम काशी परनिवासाय कामिताकरदायिने विशालाक्षमेशाय विश्वनाथाय मंगलम। जय बोलो अभयांगे स्वामी की जय। जय बोलो सीतारामचंद्र भगवान की जय। అభిషేక్ శర్మ ముదిగొండ. అరే పొద్దున్న అభిషేకేనా? అభిలాష అక్కడ మెట్టుకుంటే అభిలాష్ అభిలాష్ అదే అందుకనే నేను ఆశ్చర్యంగా అభిలాష్ అభిషేక్ బా